पाशधरार्चित शूरवरेशा केशव केशव शासक वन्दे पाशधरार्चित शूरवरेशा नारायणमलकारण वन्दे कारण कारण पूर्णवरेण्या केशव केशव शासक वन्दे पाशधरार्चित शूरवरेशा माधव माधव साधक वन्दे बाधक बोधक शुद्ध समाधे माधव माधव साधक वन्दे बाधक बोधक शुद्ध समाधे गोविंद गोविंद पुरंदर वन्दे गोविंद गोविंद पुरंदर वन्दे स्कंद सनंदन वंदित पादा स्कंद सनंदन वंदित पादा केशव केशव शासक वन्दे पाशधरार्चित शूरवरेशा विष्णु सृजिष्णु ग्रसिष्णु विवन्दे कृष्ण सदुष्ण वधिष्णु सुधृष्णु विष्णु सृजिष्णु ग्रसिष्णु विवन्दे कृष्ण सदुष्ण वधिष्णु सुधृष्णु मधुसूदन दानव साधन वन्दे मधुसूदन दानव साधन वन्दे दैवतमोदन वेदित पादा दैवतमोदन वेदित पादा केशव केशव शासक वन्दे पाशधरार्चित शूरवरेशा केशव केशव शासक वन्दे पाशधरार्चित शूरवरेशा पाशधरार्चित शूरवरेशा। धन्यवाद माताजी। हरे कृष्ण। एक निमिष। हरे कृष्ण। श्रूयते वा? तत्रापि नेटवर्क् सम्यक् नास्ति। इंटरनेट समस्या काचित् वर्तते। आमां श्रूयते वा इदानीं? इदानीं तत्रापि समस्या अत्रापि समस्या अस्ति। किञ्चित् पश्यामः, निर्विघ्नेन सर्वं कार्यं भवतु इति आशये। प्रथमतः अहं स्वागतं व्याहरामि पारस मेहता प्रभु महोदयेन। बहु धन्यवादः, भवान् आमन्त्रणं स्वीकृत्य शाब्दबोधविषये वदामि इति अङ्गीकृतवान्। यदा अहं सम्पर्कं कृतवान् झटिति एव भवन्तः मेसेज् सन्देशः अपि आगतवान् अवश्यं करोमि इति। तस्मात् बहु धन्यवादः, भवान् अङ्गीकृतवान्। अस्माकम् अदृष्ट एव भवान् आगत्य एतद् गम्भीरविषये किञ्चित् अस्माकं कृते किञ्चित् अवगमनार्थं शाब्दबोधविषये वदति इति बहु बहु आनन्ददायकविषय एव। तथैव एतत् संस्कृतसप्ताहकार्यक्रमं यद् प्रचलन् अस्ति इदानीं, एतत्तु श्रवणसंस्कार कुर्मः, शास्त्रविषये किञ्चित् जानीमः इति ध्येयं स्वीकृत्य वयम् अग्रे स्थापितवन्तः। यथा कार्यक्रमं कुर्मः इति भगवत्कृपा एव सर्वं प्रचलति। श्रोतृण सर्वे अपि आगच्छन्ति, किञ्चित् ते अपि श्रुण्वन्ति, लाभं स्वीकुर्वन् अस्ति। तथैव भवतः
कृते बहु धन्यवादः, स्वागतं। तुषार बन्दोपाध्याय इति अस्माकं मध्ये अस्ति। इदानीं तुषार नारायण प्रभु इति, तुषार बन्दोपाध्याय प्रभु हरे कृष्ण। हरे सः हरे कृष्ण प्रभु, धन्यवादः। भवान् आगतवान्। ह्यः परह्यः अपि दिनद्वय तुषार नारायण प्रभु श्रीमद्भागवतविषये उक्तवान्, प्रवचनं दत्तवन्तः। बहु सम्यक् रीत्या सः श्रीमद्भागवतविषये प्रविष्टं कृतवान् अस्माकं कृते। अद्य तृतीयदिवस भवान् शाब्दबोधविषये वदति। पारस मेहता प्रभु कृते अहं किञ्चित् एक-द्वौ शब्दं वदामि, तदनन्तरं भवान् प्रारम्भं कर्तुं शक्यते। महाभागः संस्कृतं वेदाङ्गविषये, पुनः संस्कृतविषये व्याकरणविषये अपि सम्यक् रीत्या पठितवान् पूर्वम्। आचार्य इति बिरुदः तदपि स्वीकृतवान् पूर्वं। तदनन्तरं सः व्याकरण अपि गुरुकुले किञ्चित् वृन्दावने किञ्चित् पठितवान्। तदनन्तरं वेदाङ्गविषये इदानीं सः PhD कार्यक्रमं गौडीयवैष्णवसिद्धान्तविषये कुर्वन् अस्ति इदानीं मुम्बै विद्यापीठे। तथैव केवलं पठनं न, सततं पाठनविषये अपि सः रक्तः। सदैव संस्कृतविषये बहु अनुरक्तः अस्ति। तस्मात् तत्तु निरन्तरः तस्य एकः श्रमः अस्ति। यदि फेस्बुक पेज मध्ये वा तस्य ब्लॉग मध्ये वा यदि गच्छति चेत् सम्यक् ज्ञातुं शक्यते। सः सदैव किमपि प्रोग्राम स्वीकृत्य पाठनविषये कार्यक्रमं सदैव कुर्वन् अस्ति। तत्तु बहु आनन्ददायकविषयः। तस्मात् वयं सर्वे हरे कृष्ण महामन्त्र उक्त्वा स्वागतं व्याहरामः। सर्वे मिलित्वा हरे कृष्ण महामन्त्र वदामः। हरे कृष्ण हरे कृष्ण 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 हरे हरे हरे, हरे हरे राम राम हरे राम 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 हरे हरे। भूरिश धन्यवादान् अर्पयामि भरतचन्द्र प्रभु स्वागतार्थम्। अहं तु तादृशः उन्नतः न भवामि, किन्तु यदि सर्वेषां कृपा भविष्यति तर्हि अहं किञ्चित् करिष्यामि संस्कृतविषये, अतः दर्शनविषये अपि। मम ध्वनिः श्रूयते खलु? सम्यक् अस्ति। किञ्चित् मध्ये मध्ये किमपि अन्यत् शब्दमपि आगच्छन् अस्ति इदानीं। पुनः प्रयत्नं कुरु महोदय। इदानीं सम्यक् भवति किम्? आम्, कर्तुं शक्यते। उच्चैः वदामि। आम्, सम्यक् अस्ति। अस्तु। आरम्भम्। अद्यतनः विषयः अस्माकं भवति शाब्दबोध इति। तर्हि शब्देन अथवा वाक्येन यः बोधः जायते तस्य नाम शाब्दबोधः। न्यायशास्त्रे न्यायवैशेषिके दर्शने तत्र ज्ञानं किं, यद् वयं सर्वे ज्ञानम् इति वदामः, तत् ज्ञानं किं भवति तद्विषये चर्चा अस्ति। तर्हि सर्वव्यवहारहेतुः या बुद्धिः तत् ज्ञानं परिभाषा भवति एतादृशी। व्यवहार इति इदं पाणियन्त्रम्, अयं घटः, इदं पुस्तकम्, एतादृश यः व्यवहारः। अहं मनुष्यः,
वयं सर्वे मनुष्याः, अहं पुरुषः, मम माता अस्ति, मम माता, इदम् उत्पीठिका, एषा उत्पीठिका, एतादृशः सर्वः यो व्यवहारः भवति तस्य हेतुः, तस्य हेतु या बुद्धिः अस्ति, सा बुद्धिः ज्ञानं, सा बुद्धिः इति ज्ञानं शब्देन स्वीक्रियते। तर्हि ज्ञानं द्विविधं भवति, द्विप्रकारकं। प्रथमप्रकारः स्मृतिः, द्वितीयः प्रकारः अनुभवः। तर्हि स्मृतिः संस्कारमात्रजन्यं यज्ञानं वर्तते, सा स्मृतिः। पूर्वं तस्य ज्ञानम् आसीत्। यदा वयं मन्दिरं गत्वा राधागोपीनाथस्य मूर्तिं पश्यामः, तदनन्तरं गृहमागत्य तद्विषये चिन्तनं कुर्मः। तर्हि पूर्वं यत् प्रत्यक्षं जातम् अनुभवः, तस्य तदनुभवस्य संस्काराः चित्ते, हृदये, मनसि भवन्ति। तर्हि यदा प्रत्यक्षं नासीत् तदानीं तस्य संस्कारेण जन्यं यत् ज्ञानं, सा स्मृतिः। अस्तु, अपरः प्रकारः ज्ञानस्य अनुभवः। तर्हि तस्य परिभाषा स्मृतिभिन्नम् अनुभवः। ओके, स्मृतेः भिन्नम्। अनुभवस्य चत्वारः प्रकाराः कथिताः सन्ति न्याये वैशेषिके च। न्यायवैशेषिके तर्हि प्रत्यक्षम् इति प्रथमम्, अनुमितिः द्वितीयः, उपमिति तृतीयः, शाब्दबोध चतुर्थः। प्रमाणाधारेण प्रमेयस्य विभागाः भवन्ति अत्र। यदि प्रमाणस्य भेदः तर्हि प्रमेयस्य अपि भेदः। यत् ज्ञानम् इन्द्रियजन्यं भवति तत् प्रत्यक्षम्। यत् ज्ञानम् अनुमानजन्यं भवति, अनुमानप्रमाणेन जन्यं, तद् अनुमितिः। यत् ज्ञानम् उपमानप्रमाणेन जन्यं तद् उपमिति। यत् ज्ञानं शब्दप्रमाणेन जन्यं तत् शाब्दबोधः। अस्तु, इदानीं तर्कसङ्ग्रहो इति ग्रन्थः वर्तते। इंट्रोडक्टरी लेवल, प्रारम्भिकस्तरपुस्तकं भवति न्यायवैशेषिकस्य। तत्र इदम् एषः यः विषयः भवति शाब्दबोधस्य, तत् गृहीतः स्वीकृतः वर्तते। अहं स्क्रीन् शेर् करोमि इदानीं। तर्हि माम् अनुमतिं ददातु। आम्, दत्तवान्। अनुमतिम्। आम्, इदानीं कर्तुं शक्यते। द्रष्टुं शक्यते? आम्, शक्यते। अत्र शब्दः इति किम्? तत्र उच्यते, क्षम्यताम्, मम चिह्नं दृश्यते खलु? दृश्यते महोदय। आप्तवाक्यं शब्दः, शब्दस्य परिभाषा किम्? आप्तस्य वाक्यम् आप्तवाक्यम्। आप्तः इति यथार्थवक्ता। ओके, अत्र पश्यन्तु, आप्तस्तु यथार्थवक्ता। यः मनुष्यः यथा अर्थं वदति, एज इट इज, यद् अस्ति तदेव वदति, अन्यथा न वदति, सः
आप्तः, सः मनुष्यः आप्तः। तर्हि आप्तानां वाक्यं शब्दः। यत् वाक्यम् आप्तैः कथितमस्ति तत् शब्दः इति व्यवहारः भवति। वाक्यं किं? पदसमूहो वाक्यं। क्षम्यताम्, पदसमूहः, पदानां समूहः वाक्यं। तर्हि पदम् इति किम्? क्षम्यताम्, काचित् ध्वनिः श्रूयते। केषाञ्चन म्यूट् न भवति मैक्रोफोन्। अस्तु, इदानीं एकनिमिष अहं हा। आम् धन्यवादः। तर्हि पदमिति किं? पदसमूहस्य नाम वाक्यं। पदमिति सुप्तिङन्तं पदं व्याकरणस्य परिभाषा भवति। सुबन्तं तिङन्तं वा यत् भवति तत् पदम् अस्तु व्याकरणप्रमाणेन। तर्हि पदानां समूहः, ये रामः ग्रामं गच्छति, तर्हि रामः ग्रामं गच्छति इति त्रीणि पदानि भवन्ति। तेषां समूहः रामः ग्रामं गच्छति तद्वाक्यम्। अस्तु, यथा उदाहरणार्थम् उच्यते गामानय, गाम् आनय। गो इति प्रातिपदिकं, द्वितीयविभक्ति एकवचनं गाम्। तर्हि आनय, आनय इति लोट्लकारप्रयोगः। आङ्ग्लभाषायां ब्रिङ्ग् द काव्, गाम् आनय, इदं वाक्यं भवति। गाम् आनय इति ब्रिङ्ग् द काव् वाक्यस्य उदाहरणं। पदमिति किं? शक्तं पदम्। मम पूर्वम् उक्तं सुप्तिङन्तं पदं, तत्तु भवत्येव, किन्तु तद्विशेषार्थं तद् क्षम्यताम्, विशेषरूपेण तत्र परिष्कारार्थम् अत्र उच्यते शक्तं पदं। यत् पदं शक्तं भवति, यत् ध्वनिः, यः ध्वनिः शक्तो भवति, स एव पदम्। अस्तु, शक्तं पदं, शक्तिः। आङ्ग्लभाषायां यदुच्यते that which is capable, जिसमें शक्ति है वो पद है। ठीक है, तो अत्र शक्तिः इति किम्? अत्र उच्यते अस्मात् पदात् अयम् अर्थो बोद्धव्यः इति ईश्वरसङ्केतः शक्तिः। पदं भवति, तस्य अर्थः भवति। अस्तु, अहम् अत्र एव लिखामि। पदं, पदस्य अर्थः। पदमिति ध्वनिसमूहः, ध्वनिप्रकारः, सौण्ड्, तदेव पदम्। तत् पदस्य अर्थः भवति अयं पदात्, अयम् अर्थः, अस्मात् पदात् अयम् अर्थः बोद्धव्यः इति शक्तिः। तर्हि गो, संस्कृतभाषायां गो यत् पदं भवति तस्य अर्थः ककुद्मान् लाङ्गूलवद् यः प्राणिः भवति स एव गो भवति। तर्हि तत् स प्राणिः गोपदस्य अर्थः।
ज्ञायते खलु? काचित् कश्चित् सन्देहो भवति चेत् वदतु। अस्तु, तर्हि गोपदस्य अर्थः प्राणिविशेषः। तर्हि गोपदस्य शक्तिः तत् प्राणिविशेषे भवति। तादृशमेव यत् पुस्तकमिति शब्दम् अस्ति, पदं भवति। पदम् इति ध्वनिप्रकारः। पुस्तकम् इति पदस्य कः अर्थः? पुस्तकम् इति पदस्य यस्य आकृतिः एतादृशी भवति, यस्य आकृतिः एतादृशी भवति, तत्र किञ्चित् लिखितमस्ति, ज्ञानवर्धकं किञ्चित् लिखितमस्ति, तदेव पुस्तकं भवति, पुस्तकशब्दस्य अर्थः भवति। तर्हि पुस्तकशब्देन इदं ग्रन्थं पुस्तकशब्देन एतादृशं किञ्चित् ज्ञातव्यं, बोद्धव्यं, तदेव शक्तिः। अस्तु, अत्र लिखितमस्ति ईश्वरसङ्केतः शक्तिः। तर्हि प्रश्नः भवति, अस्मात् पदात् अयम् अर्थो बोद्धव्यः, केन निश्चितमस्ति इदं? तर्हि उत्तरं दीयते अत्र नैयायिकैः, सृष्ट्यादौ, सृष्टिरचनापूर्वमेव ईश्वरेण सर्वं निश्चितं कृतमस्ति। अस्मात् पदात् अयम् अर्थो बोद्धव्यः। घटपदेन कम्बुग्रीवादिमत्वं कश्चित् अर्थः बोद्धव्यः। गोपदेन प्राणिविशेषः बोद्धव्यः। इदम् ईश्वरेण एव निश्चितमस्ति, ईश्वरसङ्केतः, सा एव शक्तिः। अस्तु, अग्रे सरामः। अत्र उच्यते, आकांक्षा योग्यता सन्निधिश्च वाक्यार्थज्ञाने हेतुः। वाक्यार्थस्य ज्ञानं तदर्थं त्रयः आवश्यकताः भवन्ति। अत्र उच्यते आकांक्षा योग्यता सन्निधि। आकांक्षा इति पदस्य पदान्तरव्यतिरेकप्रयुक्त अन्वय अननुभावकत्वम् आकांक्षा। आकांक्षा। अस्तु, उदाहरणं ददामि। इदं वाक्यं भवति, रामः ग्रामं गच्छति। अत्र त्रीणि पदानि भवन्ति। गच्छति इति पदं क्रियापदं, रामः इति कर्ता, ग्रामम् इति कर्म। अस्तु, पदानां परस्परं यत् अन्वयं भवति तदेव आकांक्षा। पश्यन्तु, यदि अहम् उक्तवान् रामः गच्छति, ग्रामम् इति नोक्तवान्। ಯಾಕೆ ಇದು ಮಾಡಿದೆ ನಾನು? ಸರಿ, ಹೋಗಿ ಸರಿ. ಈಗ ಪೇಮೆಂಟ್ ಮಾಡಿ. अस्तु, यदि वयं वदामः रामः गच्छति, तर्हि ग्रामपदं तत्र न भवति। तदर्थं कुत्र गन्तव्यं, गमनक्रियायाः कर्म किम् अस्ति तस्य ज्ञानं न भवति। तर्हि यदि वयं ग्रामपदम् अत्र लिखामः, अस्तु,
सोरि इदानीं लिखामः। तर्हि ग्रामपदं रामरूपकर्तुः कर्म कर्म भवति, तत् परस्पराकाङ्क्षा भवति। तर्हि पदस्य पदान्तरव्यतिरेकप्रयुक्त अन्वय अननुभावकत्वम्। यदि ग्रामपदं नास्ति तर्हि राम कुत्र गच्छति तत् ज्ञानं न भवति, अन्वयस्य अनुभवः न भवति। तर्हि इदं भवति आकाङ्क्षा, परस्पराकाङ्क्षा। अस्तु, योग्यता किम्? अर्थाबाधः योग्यता। अर्थस्य अबाधः योग्यता, तत्र बाधा न भवति। सन्निधिः किं? पदानाम् अविलम्बेन उच्चारणं सन्निधिः सॉरी। तथा आकाङ्क्षारहितं वाक्यम् अप्रमाणम्। यस्मिन् वाक्ये आकाङ्क्षा न भवति तत् वाक्यं सम्यक् न भवति, तत् शब्दप्रमाणं न भवति। यथा उदाहरणं दीयते, गौः अश्वः पुरुषो हस्ति, लिस्ट् भवति इदम्। ओके, गौः अश्वः पुरुषः हस्ति। एतादृशं यत् पदानां समूहः भवति, इदमपि पदसमूहः, अयमपि। तर्हि पदसमूहो वाक्यम् इति परिभाषा आसीत्, किन्तु तत् सम्यक् परिभाषा नास्ति। तत्र आकाङ्क्षायुक्तपदसमूहो वाक्यम्। अत्र गौः अश्वः पुरुषः हस्ति एतादृशानां पदानां परस्पराकाङ्क्षा नास्ति। ओके, यदि इदं भवति, सॉरी, पुरुषः गां नयति, अश्वं प्रति। अत्रापि पुरुषो भवति, गोशब्दोऽपि भवति, अश्वशब्दोऽपि भवति। गौ अश्व पुरुषः, अत्रापि गौः अश्वः पुरुषः भवति, अत्रापि गौः अश्वः पुरुषः भवति। किन्तु इदानीं किं भवति? पुरुषः गां नयति अश्वं प्रति, पुरुषः अश्वं प्रति गां नयति खलु। इदानीं पदानां परस्पर आकाङ्क्षा भवति। पुरुषः नयति, किं नयति? गां नयति। कुत्र नयति? अश्वं प्रति नयति। तादृश यत् प्रयोगः भवति तदेव वाक्यम्। आकाङ्क्षायुक्तम्, आकाङ्क्षायुक्तो यः प्रयोगः स एव वाक्यम्। अस्तु, इदानीम् अत्र पश्यतु, गौः अश्वः पुरुषः इति अत्र तु आकाङ्क्षा नास्ति, परस्पर आकाङ्क्षा नास्ति। अत्र तु आकाङ्क्षा भवति। पुरुषः नयति, किं नयति? गां नयति। कुत्र नयति? अश्वं प्रति नयति। तत् परस्पर आकाङ्क्षा यदि भवति तदेव वाक्यम्। अस्तु, तर्हि योग्यतायाः उदाहरणम् अर्थाबाधः योग्यता। अर्थस्य अबाधरूपेण ज्ञानं, यत् श्रवणेन अर्थः पूर्णतया ज्ञायते, स्पष्टतया ज्ञायते, तत् योग्यता भवति। उदाहरणार्थं वह्निना सिञ्चेत् इति वाक्यमस्ति। किञ्चित् वह्नि इति अग्नि। तर्हि वह्निना सिञ्चेत्, सिञ्चनं वह्निना न सम्भवति खलु, जलेन एव सिञ्चनं क्रियते। तर्हि
वह्निना सिञ्चेत् इति वह्निना सिञ्चनं न सम्भवति। तत्कारणेन अस्मिन् पदसमूहे योग्यता नास्ति, वह्निना सिञ्चनं न जायते, न क्रियते। अतः योग्यताभावेन, योग्यतायाः अभावेन अत्र प्रमाणत्वं नास्ति वाक्ये इति न प्रमाणम्। अस्तु, योग्यता विरहात्, योग्यतायाः अभावः। अस्तु, इति योग्यतायाः परिचयः। अपि सन्निधिः इति किं? पदानाम् अविलम्बेन उच्चारणम् अत्र उच्यते। विलम्बः मा भूत् पदानाम् उच्चारणे। तर्हि प्रातःकाले अहम् उक्तवान् गां, सायङ्काले अहम् उक्तवान् आनय। तर्हि प्रातःकाले एकं पदम् उक्तवान्, सायङ्काले अपरं पदम् उक्तवान्, तद्भवति पदसमूहः, तद्भवति वाक्यं। तन्न अविलम्बेन उच्चारणं, उच्चारणकाले विलम्बः मा स्यात्, मा भूत्। तर्हि गामानय एकत्र एव यदा उच्चारणं भवति तदेव वाक्यं भवति। सन्निधि, पदानां परस्परसन्निधि स्यात् तत्र। अस्तु, तदेव प्रमाणम्। तर्हि सान्निध्यं भवेत् पदानाम् इत्यादि पदानि न प्रमाणं, सान्निध्याभावात्। सान्निध्यं न भवति। गां प्रातःकाले, आनय सायङ्काले, तन्न युक्तम् इति एतादृशं पदसमूहो वाक्यं न प्रमाणम्। अस्तु, किञ्चित् सन्देहो वर्तते? कोऽपि सन्देहः अस्ति चेत् न। हस्तम् उत्तोलयन्तु, तदनन्तरं स्वीकर्तुं शक्यते। अस्तु, अस्तु, वाक्यं द्विविधा। ओके, द्विधा वाक्यं भवति, द्विधा, वैदिकं लौकिकं। वाक्यस्य द्वे प्रकाराः सन्ति, द्वौ प्रकारौ, वैदिकं वाक्यं, लौकिकं वाक्यं। वैदिकवाक्येषु सर्वं प्रमाणं, यानि वाक्यानि वैदिकानि तानि सर्वाणि प्रमाणानि भवन्ति। तस्य कारणं किम्? ईश्वरेण उक्तत्वात्, ईश्वरोक्तं भवति। सर्वाणि वाक्यानि ईश्वरोक्तानि, तत्कारणेन सर्वमेव प्रमाणं, सर्वमेव वेदः, सर्वोऽपि वेदः प्रमाणम्। अस्तु, लौकिकं किं? लौकिकं वाक्यं केवलम् आप्तैः उक्तं। यत् लौकिकं वाक्यम् आप्तपुरुषैः उक्तं तदेव प्रमाणम्। पश्यतु, येन केनचिदपि यदपि उक्तं तत् सर्वं प्रमाणं भवितुं नार्हति। यतोहि पूर्वम् उक्तमासीत्, यथार्थवक्ता आप्तः, आप्तैः उक्तं। यत् सत्यं वदति, यत् यथार्थं वदति, सः आप्तः, आप्तेन एव उक्तं यत् प्रमाणं भवति। अन्यत् सर्वं लौकिकं वाक्यं, लौकिकानि वाक्यानि सर्वाणि अप्रमाणं। केवलम् आप्तैः उक्तानि वाक्यानि प्रमाणम्। अस्तु, अग्रे गच्छामः। वाक्यार्थज्ञानं शब्दज्ञानं, तत्करणं शब्दः। वाक्यस्य यः अर्थः भवति तत् वाक्यार्थः, वाक्यार्थस्य ज्ञानं यद् भवति तत् शब्दज्ञानं। तस्य नाम, तस्य संज्ञा इदानीं क्रियते शब्दज्ञानं। यदि वयं शृणुमः, इदं करोतु, गामानय, अत्र गच्छ, तत्सर्वं
ध्वनिसमूहं यदि वयं शृणुमः तेन यत् ज्ञानस्य स्फूर्तिः भवति तस्य नाम शब्दज्ञानं। तत् करणं शब्दः, तद् ज्ञानस्य शब्दज्ञानस्य करणम् इति साधनं, तस्य साधनं भवति शब्दः। शब्दः इति ध्वनिः। अस्तु, इदं तु अस्माकं जातं शाब्दबोधप्रकरणं। किन्तु यदि भवन्तः इच्छन्ति किञ्चित् गम्भीररूपेण अत्र चर्चा कर्तव्या, तर्हि अहं टीकां गृहीत्वा कर्तुं शक्नोमि, यदि भवन्तः सर्वे इच्छन्ति। कर्तुं शक्यते महोदय। प्रश्नो भवति केषाञ्चन, वदन्तु। यदि प्रश्नः सन्ति चेत् कृपया हस्तम् उत्तोलयन्तु। अहं यस्, म्यूट् कुर्वन्तु, अन्म्यूट् कुर्वन्तु। वन्दना माताजी। इदानीं कर्तुं शक्यते। अहम् अन्म्यूट् कृत्वा। Sometimes there are certain sentences which might be present in the Vedic Shastras, but because we do not know what the words are, what the vocabulary are, then how do we say that they have a particular meaning? अस्तु, सम्यक् प्रश्नः। एतेषां प्रश्नः भवति वैदिकेषु ग्रन्थेषु बहवः शब्दाः भवन्ति येषाम् अर्थः वयं न जानीमः। तर्हि वैदिकानां वाक्यानां कः अर्थः इति निर्णयः केन कर्तुं शक्यते खलु, तदेव प्रश्नः, स एव। अत्र पक्षद्वयं वर्तते। यत् ये वैदिकाः ग्रन्थाः सन्ति तेषाम् अर्थः परम्परया आगच्छति, परम्परारूपेण। ये वेदानाम् अभ्यासः प्रतिदिनं कुर्वन्ति ते गुरुसकाशं गत्वा वेदाध्ययनं कुर्वन्तः अर्थानाम् अवगमः अपि कुर्वन्ति, अर्थानां ज्ञानम् अपि प्राप्नुवन्ति। तर्हि वेदपरम्परया ये अभ्यासं कुर्वन्तः सन्ति तेषाम् अर्थबोधः भवति इति एकः पक्षः। अपरः पक्षः इदमस्ति, वेदा तु सर्वे वेदाः इदानीं न उपलभ्यन्ते। बहवो वैदिकग्रन्थाः लुप्ताः भवन्ति इदानीं। ते अस्माकं तर्हि तेषां ज्ञानम् इदानीं लुप्तं भवति। येषां वैदिकग्रन्थानाम् इदानीं ज्ञानं भवति तत्तु अतीव अल्पः। जीवगोस्वामिभिः अपि तत्त्वसन्दर्भे एकः बिन्दुः ध्रियते। सर्वे वेदाः इदानीं न उपलभ्यन्ते। तत्कारणेन सर्वेषां वेदानां कः अर्थः भवति इति निश्चेतुं न शक्यते। तर्हि वेदानाम् अर्थावबोधने वयं पुराणस्य इतिहासस्य अनुगमनं कुर्मः। तैः एव वेदानां विशिष्टः यः अर्थः अस्ति तद् बोध्यते। अपि च वेदेषु
बहवः आचार्याः आसन् पूर्वस्मिन् काले, यैः वेदानां भाष्यं लिखितमस्ति। सायणाचार्यस्य वेदभाष्यम् अतीव प्रसिद्धः अस्ति। अन्येपि आचार्याः आसन् यैः वेदानां भाष्यं लिखितं, न तु सर्वेषां वेदानां, किन्तु ऋग्वेदस्य कृष्णयजुर्वेदस्य भाष्यं लिखितमस्ति। अतः तेषां टीकया, तेषां भाष्येण वयं वेदानाम् अर्थः ज्ञातुं शक्नुमः। अपि च अत्रापि विवादः भवेदेव, यतोहि वेदानां भाष्यं सर्वेषाम् आचार्याणां भाष्ये परस्परविरोधोऽपि दृश्यते। एको आचार्यः कश्चित् वदति, अपरः आचार्यः किञ्चित् अन्यद् वदति। अस्तु, तर्हि तादृशस्तु मतभेदो वर्तते एव। तर्हि यदि वेदानां सम्यक् ज्ञानम् अस्माभिः प्राप्तुम् इच्छा भवति, तर्हि सरलो मार्गः भवति पुराणानां वा इतिहासानाम् अनुगमनं कुर्मः। तैरेव वेदानाम् अर्थः इति न तु सर्वम् अर्थः, न तु सर्वोऽपि अर्थः, वेदानां प्रयोजनस्य ज्ञानं भवति, वेदानां यत् परतत्त्वस्य ज्ञानं भवति, न तु वैदिकक्रियाणां ज्ञानं, न तु कर्मणां ज्ञानं। वैदिककर्मणां ज्ञानं तु मीमांसकैरेव भवति। कुमारिलभट्ट, शबरभाष्य, शबरस्वामी, एतैः सर्वैः ये वेदाः इदानीम् उपलभ्यन्ते, तेषां कर्मणां विस्तृतरूपेण विवरणं क्रियते। दर्शपूर्णमासयाग, अपर सोमयागः, तेषां सर्वाणां यागानां कर्मणां विवरणं दीयते मीमांसकैः। तर्हि वेदक्रियाविषये यत् ज्ञानम् अपेक्षितं तत् मीमांसकैः उपलब्धव्यम्। तदेव मम उत्तरम्। I have one more doubt. In the earlier part of the lecture, your good self explained that the word, the pada, has artha. So can I deduce that the artha has energy, or the word itself has energy? The padam itself has energy, shakti. Okay, shaktam iti padam tasya paribhasha. Yasmin pade shakti bhavati, tat shaktam. Go iti padam bhavati. Go pade shakti vartate प्राणिविशेषस्य बोधनार्थम्। अश्वपदे अपि अन्या शक्तिः वर्तते प्राणिविशेषस्य बोधनार्थं। तर्हि तत् शक्त्या एव तत् पदार्थस्य ज्ञानं भवति। अस्तु, शक्तिः इति किम्? अस्मात् पदार्थ अयम् अर्थो बोद्धव्यः। From this word, this object has to be understood. Idam Shakti. This is what is Shakti. This word is connected to this object. All right. So sorry to just like I wanted to ask. There are certain words, especially mentioned in the Shastras, which are not related to the objects. For example, we learn about Bij mantras. The Bij mantras, they will never indicate towards the object. So how would you explain that? Mantreshu अपि शक्तिः भवति, मन्त्राणां पदे अपि शक्तिः भवति एव। यत् बीजं वर्तते मन्त्राणाम्, ओम् इति अपरोऽपि बीजः वर्तते,
क्लीं ऐं इति तेषामपि शक्तिः विशेषः भवति एव तत्तु मन्त्राणां या व्याख्या भवति या टीका भवति तस्मिन् आचार्यैः स्पष्टं कृतमासीत् मन्त्र बीजश्रवणे एव तस्य का शक्तिः इति ये मन्त्र जपन्ति तैः न ज्ञायते किन्तु आचार्याः यद् विवरणं ददति तैरेव ज्ञातुं शक्यते बीजस्य कः अर्थः इदं शब्दस्य कः अर्थः पदार्थः तत् ज्ञातुं शक्यते तर्हि अर्थोऽपि तेषामपि भवति अस्तु अपरः कोऽपि प्रश्नः कृपया प्रश्नः टीका वा टिप्पणी वा किमपि अस्ति चेत् कृपया हस्तम् उत्तोलयन्तु न भवति अस्तु तर्हि समापयामः अत्र किञ्चित् सारांशरूपेण आं महोदय धन्यवादः भवान् बहु विस्तृतरूपेण उक्तवान् यद्यपि विषयः बहु गम्भीरः बहु सरलरीत्या भवान् सर्वम् उक्तवान् शाब्दबोधविषये अहं किञ्चित् प्रयत्नं करोमि मम दोषसंस्कृतेन किञ्चित् सारांशरूपेण अहं वक्तुम् इच्छामि कथं वाक्येन बोधः जायते इदं दूरवाणी वा इदं कपाटिका वा यद्यपि वयं जानन्ति एतद् विषये एतद् वस्तु शब्दः एतदेव बोधते इति तदपि यदि वयम् एतत् प्रश्नः कुर्मः कथम् एतद् बोधः जायते किमर्थम् एतः बोधः जायते इति शाब्दबोधः कथम् इति प्रश्नः आगच्छति तस्मात् ज्ञानम् अर्थात् ज्ञानेन यत् भवितुम् अर्हति कथं ज्ञानम् इति किमर्थं ज्ञानस्य परिभाषा किम् इत्युक्ते व्यवहारस्य हेतुः इति प्रभुः उक्तवान् व्यवहारस्य हेतुः बुद्धिः तद्बुद्धेः ज्ञानं सञ्जायते ज्ञान अर्थात् व्यवहारस्य हेतुः इति ज्ञातं तदनन्तरं प्रभु उक्तं ज्ञानस्य परिभाषा किं ज्ञानम् अर्थात् किं ज्ञानम् अर्थात् स्मृतिः च अनुभवः द्वौ अपि ज्ञानम् इति वर्तते स्मृतिः अर्थात् यत् संस्कारेण यद् भवति तत् स्मृतिः संस्कारेण संस्कारस्य प्रभावेण यद् अनुभवेन संस्कारस्य स्मृतिः संस्कारप्रभावेण यद् भवति तत् स्मृतिः तत् कारणेन यद् भवति तद् ज्ञानं स्मृतिज्ञानम् इति तदनन्तरम् अनुभवः अनुभवः इति अपि उक्तवान् तदपि त्रीणि रूपाणि सन्ति प्रत्यक्ष अनुमान तदनन्तरं शब्दप्रमाण उपमान तदनन्तरं शब्दप्रमाण चतस्रः भागः कर्तुं शक्यते यद् इन्द्रियजन्य यदस्ति ज्ञानं तत् प्रत्यक्षप्रमाणं यद् अनुमानेन यद् भवति तद् अनुमानप्रमाणं सादृश्यज्ञानेन यद् भवति तद् उपमानप्रमाणं तदनन्तरं यद् शब्दप्रमाणेन यद् भवति शब्दस्य तत् शब्दप्रमाणम् इति जानीमः
तदनन्तरं प्रभुवर्यै उक्तं शब्दः अर्थात् किं? शब्दः अर्थात् यथार्थ यद् वक्ता अर्थात् आप्तवाक्य यद् अस्ति तदेव शब्दः इति। परिष्कारं करोतु प्रभु यदि किञ्चित् समस्या अस्ति। वाक्यं पदसमूहः वाक्यम् अर्थात् किम्? आप्तवाक्यम् इति उक्तवान्। वाक्यम् अर्थात् किं? वाक्यं पदसमूहः, परन्तु सर्वं पदसमूहः एव वाक्यं वा? न। पदसमूहः अर्थात् अविलम्बेन यदस्ति, सन्निधिः यदस्ति, पुनः तद् वाक्यमपि किमपि आकाङ्क्षा यत्र वर्तते तद् वाक्यमिति वक्तुं शक्यते। पुनः आप्तवाक्यम् अर्थात् किम्? आप्तवाक्यम् अर्थात् तत्रापि वैदिक पुनः लौकिक आप्तवाक्यम् इति द्वौ भागः। तत्र वैदिक अर्थात् सर्वत्र वैदिक यदस्ति तत्सर्वं प्रमाण एव, अपौरुषेयग्रन्थः कारणेन तत्सर्वं वैदिक ईश्वरकृत तत्कारणेन तत्सर्वं प्रमाण एव। लौकिक अपि आप्तैः यदुक्तं तत् प्रमाणम् इति ज्ञातुं शक्यते। आप्त अर्थात् किं? यद् दोषरहित तद्विषयेन सम्यक् अर्थात् तत्रैव इदानीम् उपसंहारः अभवत्। प्रायः तद्विषये इतोपि बहु दीर्घः सर्वम् अस्ति, परन्तु शब्दज्ञानं कथं भवति, वैदिकग्रन्थस्य विषये अपि पारम्परिकरीतेन कथं ज्ञातुं शक्यते यद् वैदिकग्रन्थे किम् अस्ति इति सर्वं पारम्परिकरीत्या गुरु मुखेन यद् वर्तते तद् वैदिक प्रमाणं। तदनन्तरम् आप्तवाक्यैः यद् श्रुतं तद् लौकिक प्रमाणं, लौकिक शब्द प्रमाणम् इति। अर्थात् संपूर्णतया यथार्थ ज्ञातं कथं ज्ञायते इति शाब्दबोधविषये अद्य मुख्य विषय इति अहं मन्ये। यथार्थज्ञानं कथं बोध्यते, कथं वयं ज्ञातुं शक्यते इति तद् परिभाषा किञ्चित् अद्य प्रायः मनसि किञ्चित् इदानीम् अद्य जानीमः। तदनन्तरम् इतोपि किमपि अस्ति चेत् कृपया वदतु महोदय। अस्तु, एकः प्रश्नः भवति वन्दना महोदयायाः। Please correct me if I am wrong. Can I say that every word can be explained unendingly such that it can become a play of intellectual jugglery? उदाहरणम् अस्ति किञ्चित्? अहं न जानामि। भवत्याः आशयः किम् अस्ति अत्र? What do you want to say actually? You can speak. Yeah. For example, if I want to explain what is a book, like if I utter a word book, so that means I have to unendingly go on. Either to I show a book, suppose somebody has not seen a book, then we have to go on explaining it. A book is something which looks like this, which has the contents of this, and then we show it, and this is what I mean. So it can become an intellectual kind of a thing that we go on explaining about a pad or a word. Not necessarily, because there is, see, the Nayayikas are always very particular about their definitions. So if they want to, संस्कृतेन वदामि अथवा आङ्ग्लभाषायां वदामि? संस्कृतेन वक्तुं शक्यते। अस्तु, नैयायिकाः परिभाषासु अतीव
नियमिताः भवन्ति, तेषां परिभाषाः सम्यक् भवन्ति। यतोहि यदि पदार्थस्य निरूपणं कुर्मः तर्हि स्वल्पेन एव वाक्येन करणीयः। पदार्थस्य लक्षणं किञ्चित् भवति, तेषां मते पृथिवीतत्त्वम्। उदाहरणार्थं पृथिवी इति किं? गन्धवती पृथिवी, यस्मिन् द्रव्ये गन्धो भवति, स्मेल् भवति, तदेव पृथिवी। एतादृशमेव परिभाषा भवति। तर्हि पुस्तकम् इति किं? तर्हि यस्य पृष्ठाः भवन्ति, यस्मिन् किञ्चित् लिखितम् अस्ति, तदेव पुस्तकं। तादृशी एव परिभाषा भवति। तर्हि बृहत् पुस्तकम् अस्ति, लघुपुस्तकम् अस्ति, कर्गदे निर्मितं पुस्तकं, कर्गदेन निर्मितम्, अथवा अङ्कजाले डिजिटल् रूपेण यत् पुस्तकम् अस्ति, तदपि सर्वं पुस्तकमेव। तस्य परिभाषा लघ्वी करणीया। द डेफिनेशन् शुड् बि कन्सैस्। सो नैयायिकाः एतस्मिन् विषये पटवः भवन्ति, दे आर् एक्स्पर्ट्। अस्तु, हरे कृष्ण, धन्यवादः। तुषार नारायण प्रभु, रोहित शर्मा जी यदि किमपि वक्तुम् इच्छति चेत् कृपया वदन्तु। तुषार बन्धु उपाध्याय महोदयस्य कृते अवसरम्। आम्, तुषार प्रभु, हरे कृष्ण, कृपया। हरे कृष्ण। श्रूयते। आम्, इदं सर्वं श्रुत्वा अमोदिषि। अयं तु मम कृते नवीनविषयः, परन्तु आनन्दं तु भवति एव। कर्णरसायनं भवति। धन्यवादः महोदय। अतीव सम्यक् रीत्या भवद्भिः सर्वं प्रतिपादितम्। किमपि अत्र प्रश्नानि नास्ति। नमो नमः। हरे कृष्ण। रोहित शर्मा जी। प्रणामाः पारसमहिता महोदयः, भरत जी, कैसे शिक्षा समूहः, सर्वेषां कृते च प्रणामः। वक्तव्यं किमपि नास्ति, सामान्यं अत्र तु नाम यद्यपि किं वक्तव्यम् इत्युक्ते अहं तावत् वैयाकरणः, पुरतः सन्ति नैयायिकाः, तर्हि नैयायिकानां वैयाकरणानां तु परस्परं प्रतिदिनं स्पर्धा जायमाना एव भवति। तस्मात् तु वक्तव्यस्य कापि चिन्ता तत्र नास्ति। तदेव नाम पदानां विषये सुष्ठु प्रतिपादितम्, अपि च नाम पदं नाम किं, वाक्यं नाम किम् इत्यत्र नैयायिकानां मते अनन्तरं वैयाकरणानां मते कश्चन मतभेदः अस्ति एव। तत्र पदसमूहो वाक्यम् इति तत्र अस्ति। व्याकरणे तावत् एकतिङ् वाक्यम् इति वदन्ति, नाम तिङन्तं यत्र भवेत्, क्रियापदं यत्र भवति तदेव वाक्यम् इति वैयाकरणाः अङ्गीकुर्वन्ति। तत्र तत्र अस्माकं नैयायिकानां च भिन्नं भिन्नं मतम् अस्ति। तेषां स्थाने तेषां मतम् अस्माभिः ग्राह्यं, व्याकरणस्थाने व्याकरणस्य मतम् अस्माभिः ग्राह्यम् इति सर्वं भवति। अपि च एतादृशाः बहवः विषयाः भवन्ति, परन्तु अत्यन्तं नाम हृदय, यद्यपि एतादृशाः विषयाः अत्यन्त सरलरीत्या अवगमनं न भवति। एतादृशानां विषयाणां, न शास्त्रीयविषयाणाम् अत्यन्त सरलतया अवगमनम् अतीव दुष्करम्। अध्ययनकाले अस्माभिः एतस्य अध्ययनं प्रायः एकवर्षात् कृतं, तथापि एतद् अवगमनं बहु कष्टेन अभवत्। महोदयः तु एकवारम् एव, एकहोराभ्यन्तरे एव पाठयित्वा सर्वमपि नूतनानां कृते एतद् विषयम् अवगमयितवान् इत्युक्ते महोदयस्य परिश्रमः एव एषः। अपि च
एतादृशाः बहवः विषयाः भवन्ति। पुनः पुनः महोदयं वयम् अत्र द्रष्टुम् इच्छामः इत्यपि अस्ति एव। एतावदेव उक्त्वा अत्र नाम अहं विरमामि। धन्यवादः भरतजी, समयं दत्तवान् भवान्। महोदय, भवानपि अत्र आगत्य अस्माकं मध्ये सर्वेषां ज्ञानवर्धनं कृतवान् इति भवतः अपि धन्यवादः। भूरिशः धन्यवादः महोदय। धन्यवादः। धन्योऽस्मि। यः कोऽपि वक्तुम् इच्छति वा? वीणा माताजी वा वन्दना माताजी तु प्रश्नं पृच्छति। वीणा माताजी किमपि? हरे कृष्ण। अहं तु किमपि न जानामि। इदानीमेव अभ्यासं कर्तुं प्रारम्भं कृतवती। श्रुत्वा बहु आनन्दम् अभवत्। किं किं भवति व्याकरणे तथा नैयायिकरणे एवं भिन्नाः अपि अस्ति इति श्रुत्वा इदानीं रोहित् गुरुजी अपि वदन्ति उक्तवान् व्याकरणे किञ्चित् भिन्नाः सन्ति, न्यायशास्त्रे किञ्चित् भिन्नाः सन्ति इति इदानीमेव ज्ञातवती। अतः ज्ञानं दत्तवान् महाभागः, धन्यवादः। बहु सरलरीति उक्तवान्, बहु सुन्दरम्। धन्यवादः। तर्हि अन्ते उपसंहारं कुर्मः। महोदयेन भूरिशः पुनः पुनः धन्यवादः अर्पयितुम् इच्छामि। अन्ते शान्तिपाठेन विरमामः। माताजी कृपया, वीणा माताजी शान्तिपाठं करोतु। आं महोदय। काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी। काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी। देशोऽयं क्षोभरहितः सज्जनाः सन्तु निर्भया। देशोऽयं क्षोभरहितः सज्जनाः सन्तु निर्भयाः। सज्जनाः सन्तु निर्भयाः। हरे कृष्ण। हरे कृष्ण। धन्यवादः। ये श्रोतुम् आगच्छन्ति ते सर्वेषां कृते अपि धन्यवादः व्याहरामि। पुनः अग्रिमदिवसे श्वः अपि कार्यक्रमं भवेत्, अवश्यं भवति। सर्वेषां कृते पुनः अहं स्वागतं करोमि। इदानीमेव कृपया आगच्छन्तु। बन्धुबान्धवैः अपि वदन्तु यथा कार्यक्रमं प्रचलति इति। श्वः षट्सन्दर्भविषये श्री वेणुगोपाल महोदयस्य प्रवचनम् अस्ति, भविष्यति। कृपया आगच्छन्तु। धन्यवादः पारस्परं। हरे कृष्ण। भूरिशः धन्यवादः। हरे हरे कृष्ण। कृष्ण। हरे कृष्ण। हरे।